कृत्वा योगाभ्यासं व्यायामं प्राणायामं च करोमि। प्राणायामं कृत्वा विश्रामं करोमि। विश्रम्य स्नानं करोमि। स्नात्वा यज्ञं करोमि, यजामि। इष्ट्वा प्रातरशनं करोमि। प्रातरशनं कृत्वा पाठाभ्यासं करोमि। पाठाभ्यासं कृत्वा पुनः वार्तालापं करोमि। वार्तालापं कृत्वा पाठसञ्चालनं करोमि। कृत्वा पठित्वा लिखित्वा अवगतम्? प्रातः 4 वादने उत्तिष्ठामि। उत्थाय नित्यकृत्यानि करोमि। ईश्वरं स्मरामि। ईश्वरं स्मृत्वा नित्यकृत्यानि करोमि। कर्माणि करोमि। यज्ञं कृत्वा किं करोति? प्रातरशनं कृत्वा किञ्चित् समये दूरदर्शनं पश्यामि। अभ्यासं करोति। अत्र असमापकक्रियाः पठितुं पठित्वा अवगतम्? पठित्वा अन्यकार्यं करोति। पठितुम् अत्र पठितुं सन्नद्धः। अवगतम्? अवगतम्। वाक्यप्रयोगं कुर्वन्तु। अद्य शिबिरः आसीत्। किं कार्याणि कृतवन्तः एकः वदति। किं कृत्वा किं कृतवान्, किं कर्तुं सञ्जातः अभवत् इति वदन्तु। अहं प्रातः 4 वादने उत्थितवान्। उत्थाय नित्यकृत्यानि कृतवान्। नित्यकृत्यानि कृत्वा योगाभ्यासं प्राणायामं कृतवान्। प्राणायामं च कृतवान्। योगाभ्यासं प्राणायामं च कृत्वा ब्रह्मयज्ञं कृतवान्। अस्तु, उत्तमम्। अन्या महोदय, अन्या भगिनी, अन्यः महोदयः वदन्तु। ब्रह्मयज्ञं कृत्वा देवयज्ञं कृतवती। देवयज्ञं कृत्वा अल्पाहारं कृतवती। अल्पाहारं कृत्वा संस्कृतपाठाभ्यासं कृतवती। उत्तमम्। पाठं कृत्वा वदन्तु। संस्कृतपाठाभ्यासं कृत्वा भवती एव वदति विनोदा भगिनी, सर्वे वदन्तु। एक एव अस्ति।
अहं वदामि वा? वदतु अहं वदतु 9:00 खादयितुं पाकशालां गतवती। पक्तुम् गत्वा अहं 9:00 भोजनं पक्तुं पक्तुं पर्याप्तं भोजनं न पक्तुं पर्याप्तम् अहं 9:00 पक्तुं भोजनशालां गतवती। उत्तमम् गत्वा भोजनं कृतवती। स्वीकर खादितवती। स्टाफ स्टेशन है ना మాతాజీ కనబడతలేదు, డ్రాప్ అయినట్టున్నారు. మరి కనెక్టివిటీ ఏదో ప్రాబ్లం వచ్చినట్టుంది. एकमेकं वदतु, दिनचर्यां वदन्तु। अद्य शिबिरः। मम नाम चन्दना। वदतु। अहं 5:00 उत्तिष्ठामि। 5:00 उत्तिष्ठामि। पञ्चवादन पर्यन्तं 5:00तः 6:00 पर्यन्तं ध्यानं कृतवती। ध्यानं कृत्वा 8:00 अहं गृहकार्यं कृतवती। पाकशाला कार्यं कृतवती। वदतु। 9:00 मामन् टिफिन ब्रेकफास्ट अल्पाहारं प्रेषितवती। कुत्र प्रेषितवती? मामन् श्वशुरः। अनन्तरं 9:00 पर्यन्तं अहं पाकशाला कार्यं
कृतवती सम्यक् अन्यः एक अन्यः वदतु वदतु एक- वदतु एकादशवादने संस्कृत गृहकार्यं कृतवती अस्तु बहु सम्यक् अस्ति अद्य एकदिवसीय विश्वसम्बन्धमाध्यमेन शिबिरः अस्ति भवतां दिनचर्या कथमासीत् अद्य 5 वादने अथवा 4 वादने कः उत्थितवान् कः 4 वादने उत्थितवान् अहं गुरुजी लक्ष्मणराव महोदय अन्यः अहं पुष्पाजी अप्पलनायडु चतुर्वादनम् उत्थितवती सम्यक् अन्यः कः अहं सार्धचतुर्वादनम् उत्थितवती चतुर्वादने भवती अद्य शिबिरे अस्ति भवती अपि प्रातःकाले उत्थितवती प्रतिदिनम् उत्तिष्ठति 5 वादनं प्रतिदिनं 5 वादनम् उत्थितवती अद्य शिबिरः अद्य योगशिबिरः अस्ति शिबिरार्थम् अद्य अस्तु भवती शिबिरार्थी कल्याणी माता अपि शिबिरार्थिनी पुष्पाजी शिबिरार्थिनी अन्यः लक्ष्मणराव महोदय अन्यः लक्ष्मणार्य कदा उत्थितवान् अहं 3:30 उत्थितवान् जी आचार्य महोदय 3:30 उत्थास्यति प्रतिदिनं उत्थितवान् रात्रौ कदा स्वपिति शयनं करोति 10:30 10:30 शयनं करोति 3:30 उत्तिष्ठति प्रतिदिनं गुरुजी एवं निद्रा नागच्छति किम् आगच्छति गुरुजी वदतु भवतां दिनचर्या 3:30 अनन्तरं किं करोति अहं 3:30 उत्थास्यति सम्यक् वदतु किमर्थं भो भवान् ब्रह्ममुहूर्ते उत्तिष्ठति एवं दोषाः मा वदतु अशुद्धं मा वदतु ब्रह्म अशुद्धं वदति किम् गुरुजी सम्यक् रूपेण वदतु भवान् त्वरितगतेन चञ्चलगतेन मा वदतु सम्यक् रूपेण स्थिरत्वेन भवान् वदतु अधुना पुनः अहं 3:30 उत्तिष्ठति उत्थितवान् पुनः मा विस्मरतु अनन्तरं 3:30तः 1:04 पर्यन्तम् अहं प्रातः स्मरणं ईश्वर प्रातः स्मरणं कृतवान् आम् 1:04तः 4:30 पर्यन्तम् अहं क्षम्यतां विघ्नः अभवत् आम् ओम गुरुमाता लक्ष्मणार्य दिनचर्यां वदति भवती शृणोतु शुद्धं करोतु आम् वदतु लक्ष्मणार्य ओम गुरुजी अहं सः कदापि अत्र नागच्छति सम्मुखे नागच्छति लक्ष्मणार्य किमर्थम् सः आपणे अस्ति तदर्थं केवलं श्रवणं शब्दमेव आगच्छति तस्य
वदतु चतुर्वादने उदतिष्ठामि तिष्ठामि उदतिष्ठम् तिष्ठामि लक्ष्मणार्य महोदयस्य संपूर्णं न जातं। लक्ष्मणार्य महोदयस्य संपूर्णं न जातं। लक्ष्मणार्य भवान् संपूर्णं करोतु। आचार्य महोदय संपूर्णं करोतु। अहं चतुर्वादनतः सार्धचतुर्वादनपर्यन्तम् अहं ऊष्मजलं पीतवान्। सार्धचतुर्वादनतः पञ्चवादनपर्यन्तम् अहं स्नानं कृतवान्। पञ्चवादनतः सार्धसप्तवादनपर्यन्तम् अहं प्राणायामम् आसनं पर्यन्तम् अहं ब्रह्मयज्ञं च दैवयज्ञं कृतवान्। अनन्तरम् अष्टवादनपर्यन्तम् अहं किञ्चित् गृहकार्यं कृतवान्। सार्ध अष्टवादनतः नववादनपर्यन्तम् अहम् अल्पाहारं कृतवान्। अथवा सार्धनववादनतः अहं वैदिकसत्सङ्गं च यज्ञं करोमि। अहम् आर्यसमाजं गच्छति कर्तुं यज्ञं कर्तुम् आर्यसमाजं गच्छामि माता गच्छामि। अनन्तरम् अहम् आर्यसमाजं किमर्थं गच्छति? यज्ञं कर्तुम् आर्यसमाजं गच्छामि। अनन्तरम् अहं गमिष्यामि माताजि। अवगतम्। उत्तमम्। अत्र प्रयोगः भवान् कः पर्यन्तं कृतवान्? अत्र किं करणीयमस्ति? पठित्वा पठितुं, लिखित्वा लिखितुं, तुमुन् प्रयोगं कृत्वा कुर्वन्तु। एकवाक्यम् अहं वदामि। अहं पठितुं विद्यालयं गच्छामि। विद्यालये पठित्वा गृहं गच्छामि। एतादृशवाक्यनिर्माणं कुर्वन्तु। अहं प्रातरासनं कृतवान्। प्रातरासन कृत्वा गुरुकुलं गतवान्। गुरुकुलं संस्कृतं पठितं पाठशालां गतवान्। पठितवान्। संस्कृतं पठित्वा पाठशालायां गृहं पाठशालां गृहम् आगच्छत्। अहं संस्कृतं पठित्वा पाकशालां गतवान्। पाकशालां गत्वा भोजनं पक्ववान्। भोजनं पक्वा भोजनं परिवेशितवान्। अन्यक्रियारूपाणि अहम् अद्य अभ्यासं कारयामि। अत्र नूतनक्रियाः सन्ति। नूतनक्रियाणाम् अभ्यासः। पठित्वा पठितुम् अवगतं? सर्वेषाम् अवगतम्? अवगतं माताजि।
अत्र पश्यन्तु नूतनक्रियाः सन्ति। भर्जयति भर्जयति अत्र भर्जयति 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 अत्र दृश्यते सम्यक् दृश्यते दृश्यति भर्जनं करोति भर्जनं भर्जन्यम् अर्थं भर्जनं भर्जनं गुरुजी भर्जनं परिवेशयति अत्र माता परिवेशयति पुत्रीं परिवेशयति परिवेशनं किञ्चित् कठिनमस्ति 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 माताजि परिवेशयति अत्र भर्जनं करोति भर्जनं किमर्थं भर्जनं వేపుడు అనుకుంటాను. ఆచార్యజీ నన్ను హోస్ట్ చేస్తారా? నేను స్పాట్ లైట్ చేస్తాను మాతాజీని. परिवेशितवन्तः परिवेशयन्ति अत्र पश्यन्तु अहं मुखेन वदामि मुखेन मुखमस्ति मुखं मुखेन वदामि मुखेन नेत्रद्वयं पश्यामि नेत्रद्वयम् अस्ति अवगतम् अत्र पश्यन्तु श्रोतुं शक्यते हा श्रुतं शक्यते आम् मुखेन वदामि मुखमस्ति मुखं मुखेन वदामि मुखेन वदामि नासिका अस्ति नासिकया जिघ्रामि नासिकया जिघ्रामि नासिका अस्ति नासिका नासिकया जिघ्रामि उपनेत्रेण पश्यामि उपनेत्रेण पश्यामि उपनेत्रम् अस्ति उपनेत्रम् उपनेत्रम् उपनेत्रेण पश्यामि केन पश्यामि उपनेत्रेण पश्यामि उपनेत्रेण पश्यामि उपनेत्रेण पश्यामि शारदा भगिनी अस्ति मुखमस्ति मुखमस्ति मुखम् एतदपि मुखम् एतदपि मुखम् मुखेन पश्यामि केन वदति मुखेन वदति शारदा केन वदति मुखेन वदति मुखेन वदति केन वदति नासिका अस्ति किमस्ति नासिकया जिघ्राति नासिकया जिघ्नाति जिघ्राति उपनेत्रमस्ति उपनेत्रं किमस्ति उपनेत्रेण पश्यति उपनेत्रेण पश्यति केन पश्यति उपनेत्रेण पश्यति उपनेत्रेण पश्यति केन वदति मुखेन वदति मुखेन वदति मुखेन वदति केन जिघ्राति नासिकाया जिघ्राति नासिकाया जिघ्राति नासिका
नासिक अग्निपेटिका नासिका नासिकाया नासिकया जिघ्राति नासिकया श्रोत्रम् श्रोत्रेण कर्णः कर्णः श्रोत्रम् कर्णः श्रोत्रः कर्णेन शृणोति कर्णेन शृणोति केन शृणोति कर्णेन शृणोति शृणोति अथवा कर्णेन शृणोति शृणोति हस्तेन हस्तः हस्तः हस्तेन कार्यं करोति हस्तेन कार्यं करोति हस्तेन कार्यं करोति हस्तेन कार्यं करोति किमस्ति हस्तेन कार्यं करोति कार्यं करोति कार्यं करोति किमस्ति हस्तेन कार्यं करोति वदतु किमस्ति लेखनी अस्ति किमस्ति लेखनी अस्ति शारदा लेखन्या लिखति शारदा लेखन्या लिखति शारदा केन लिखति लेखन्या लिखति शारदा केन लिखति लेखन्या शारदा केन लिखति शारदा लेखन्या लिखति लेखन्या लतया देवक्या लेखन्या लिखति शारदा केन जिघ्राति नासिकाया जिघ्राति संपूर्णवाक्यं शारदा नासिकया जिघ्राति नासिकया जिघ्राति केन पश्यति उपनेत्रेण पश्यति शारदा उपनेत्रेण पश्यति उपनेत्रेण पश्यति शारदा केन पश्यति उपनेत्रेण पश्यति शारदा कया जिघ्नाति कया शारदा नासिका नासिकया जिघ्राति शारदा कर्णेन शृणोति कर्णेन शृणोति शारदा केन कार्यं करोति शारदा केन कार्यं करोति शारदा केन वदति शारदा मुखेन वदति केन वदति मुखेन वदति अवगतं गुरुमाताजी सम्यक् अवगतम् शारदा मुखेन वदति अहं मुखेन वदामि मुखेन मुखमस्ति मुखेन वदामि हस्तेन कार्यं करोमि हस्तेन कार्यं करोमि श्रवणेन शृणोमि श्रवणेन शृणोमि अहं श्रवणेन शृणोमि मुखेन वदामि मुखेन गायामि गानं गायामि भोजनं खादामि लेखन्या लिखामि लेखन्या लिखामि लेखन्या लिखामि लेखन्या लिखामि चषकेन जलं पिबामि चषकेन जलं पिबामि चषकेन जलं पिबामि
अहं चषकेन जलं पिबामि चषकेन जलं पिबामि अहं करवस्त्रेण प्रोक्षणं करोमि अहं करवस्त्रेण रोचकं करोमि अहं चमसेन खादामि अहं चमसेन खादामि अवगतम् अवगतं न फेनकेन फेनलम् अस्ति फेनलः अस्ति फेनिलेन स्नानं करोमि फेनलेन स्नानं करोमि स्नानं करोति शारदा करोति अहं करोमि अवगतं न अवगतं वयं अवगतं न अवगतं माताजि स्नानं करोमि वाक्यनिर्माणं कुर्वन्तु फेनकेन स्नानं करोमि अहं फेनलेन स्नानं करोमि फेनकेन दन्तलेपनं करोमि अहं कर्तरि अस्ति कर्तर्या खण्डनं करोमि कर्तर्या खण्डनं करोमि कर्तरि कर्तर्या खण्डनं करोमि अहं कर्तर्या खण्डनं करोमि अवगतम् अहं कर्तर्या खण्डनं करोमि कर्तरि अस्ति कर्तर्या खण्डनं करोमि करोति भवती करोति अहं करोमि चमसेन खादामि उपनेत्रेण पश्यामि उपनेत्रेण पश्यामि पश्यामि उपनेत्रेण पश्यामि अहं उपनेत्रेण पश्यामि अहं चषकेन पिबामि जलं पिबामि अवगतं न अवगतं सौचिकः अस्ति लक्ष्मणार्यः कर्तर्या वस्त्राणि कर्तयति लक्ष्मणार्यः कर्तर्याः वस्त्रं कर्तयति सूचिकया सेवनं करोति कया सेवनं करोति लक्ष्मणार्यः लक्ष्मणार्यः सूचिकया कया सेवनं करोति लक्ष्मणार्यः सूचिकया सेवनं करोति सूचिकया सेवनं करोति सूचि अस्ति सूचिकया लक्ष्मणार्यः सीवनं करोति कया सीवनं करोति लक्ष्मणार्यः सूचिकया सीवनं करोति नूतनवाक्यनिर्माणं कुर्वन्तु फेनिलः फेनिलेन स्नानं फेनिलेन चमसः अहं चमसेन खादामि चषकः अहं चषकेन जलं पिबामि
अहं चषकेन अहं चषकेन जलं जलं पिबामि चषकः चषकेन चमसः चमसेन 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 फेनिलः फेनिलेन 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 लेखनी लेखन्या लेखन्या कन्या कर्तरी कर्तरि कर्तर्या किमस्ति कास्ति मा- कास्ति मापिका मापिका अस्ति मापिकया मापिकाया मापिकया किं करोमि मापिकया मापनं करोति मापनं करोति